ब्रह्मदेवमहे ज्ञाया रागम दीक्षितेभ्यः श्रीवैष्णवेभ्यः वेदविद्भ्यः नानागोत्रेभ्यः नानानयमेभ्यः वासुदेव पुण्याहवचन मंत्र जपदक्षिणा ओम लज्जायै नमः द्वारगुम्भयोः ज्येष्ठायै नमः ओम विद्यायै नमः द्वारपार्श्वे पूर्वदिग्द्वारतोरणध्वजगुम्भदेवताभ्यो नमः ये ते गन्धाक्षतपुष्पधूपदीपोत्तरीय आभरणाद्यलङ्काराः सर्वोपचाराः अमृत नैवेद्यं समर्पयामि मुखे शुद्ध आजमनीयं समर्पयामि औपचारिकेन स्नापयामि स्नानानन्तरे शुद्ध आजमनीयं समर्पयामि वस्त्रं समर्पयामि शुभं क्षमायै नमः द्वारगुम्भयोः ओम श्रियायै नमः ओम सृष्ट्यै नमः गोरपार्श्वयोः देव्याः पद्मावतीनाख्याः नवदिनसङ्कल्पभूहद्वकनवगुण्डात्वक श्रीकोटिस्कनकाम्बरसहितमल्यपुष्पमहायागसमये वेदहितिहासपराणाधीङ्गवतार्या प्रथमतः ऋग्वेदप्रिये पुरोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम् अग्निपूर्वेभिर्षिभिर्जो नूतनैः हविराशि स्वाहा दिश प्रदिशा आदिशो विदिशा उद्दिशो दिग्भ्य स्वाहा ऐन्द्र प्राणोऽङ्गे निधीत ऐन्द्र वहवन्न वहवन्न अहमन्नादो ओहमन्नादः यत्क्रमं च मिथुनादेकम् अवधीः काममोहितम् श्रीमहाभागवत प्रिय महाभागवत पारायणमधारय अरुळप्पाळ महाभागवतम् नरत्नं तस्मै नमो मुनिवराय पराशराय श्रीभाष्यप्रिये श्रीभाष्यपारा अधीतसाङ्गशिरस्कस्य शिरस्कवेदस्य अधिगत अल्पस्थिर अल्पास्थिर फल केवल कर्मज्ञानतया वैकुण्ठभूपतिम् श्रीपाञ्जलात्रागमान् तत्तद्वैदिकदान्त्रिकप्रणयिनान् पूज्याभिलासान् श्रजान् भारद्वाजपदोपगाजनसुधी साण्डल्यमौञ्जाजनान् पञ्चार्षिन् सहोषितान् कुलगुरून् वन्दे महायोगिना महावः तान् महावः जातभेदो लक्ष्मीमनपरामिणी
महाविद्महे विष्णुभक्ते धीमहि तन्नो अस्ति प्रचोदयात्। पद्मिनि पद्महस्ते महोदयः जगत्कुण्डलः जगद्रक्षणार्थ नवदीर्णस्य श्रीभूनिला पद्मावतीहायका समेत श्रीश्रीवास्वामिनः प्रीत्यर्थम् अस्याः विरदेव्याः पद्मावतीनाध्यक्ष्याः ृंदे पृथिव्यां पृष्ठमेनाभुजिष्ठान्तेन भवद्भक्तिमुखेन कर्तमेन प्रजा भूता प्रोक्षणी प्रणीता Thank you.
आगे नमः।